श्री शनि स्तोत्र। ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनंदनः मार्तंडजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वापस्त्वन्तर्दशासु च मंदः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलां जनप्रख्यं मंदचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनंदनः मार्तंडजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वापस्त्वन्तर्दशासु च मंदः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक् प्रजापतियमौ
देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनन्दनः। मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्त्वन्तर्दशासु च। मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः। स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः। स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः। षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं।
क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनंदनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्त्वन्तर्दशासु च मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम् आवाहनं न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देव परिपूर्णं तदस्तु मे कोणनीलाञ्जनप्रख्यं मन्दचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा
न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलह प्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनंदनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्म लग्ने च वापस्त्वन्तर्दशासु च मंदः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम् आवाहनं न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देवा परिपूर्णं तदस्तु मे कोणनीलाञ्जनप्रख्यं मंदचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलह प्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनंदनः
मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्त्वन्तर्दशासु च मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम् आवाहनं न जानामि विसर्जनम् पूजां नैव हि जानामि क्षमस्व परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देव परिपूर्णं तदस्तु मे कोणनीलाञ्जनप्रख्यं मन्दचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनंदनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्त्वन्तर्दशासु च मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्
आवाहनं न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देवा परिपूर्णं तदस्तु मे कोणनीलाञ्जनप्रख्यं मंदचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलह प्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्त्वन्तर्दशासु च मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम् आवाहनं न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देवा परिपूर्णं तदस्तु मे कोणनीलाञ्जनप्रख्यं मंदचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं
नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलह प्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनंदनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्म लग्ने च वापस्त्वन्तर्दशासु च मंदः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम् आवाहनं न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देवा परिपूर्णं तदस्तु मे कोणनीलां जनप्रख्यं मंदचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः
शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलह प्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनंदनः मार्तंडजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्म लग्ने च वापस्त्वन्तर्दशासु च मंदः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः। स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देवा परिपूर्णं तदस्तु मे। कोणनीलां जनप्रख्यं मंदचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चर कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलह प्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। ओम शनैश्चरः स्वधाकारी छाया भूः सूर्यनंदनः मार्तंडजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो
नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्त्वन्तर्दशासु च मन्दः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितौ मित्रे समश्चाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनं पूजां नैव हि जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देव परिपूर्णं तदस्तु मे। कोणनीलाञ्जनप्रख्यं मन्दचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते।